अथ राज विद्या राज गुह्य योग नामको नवमो अध्यायः आरभ्यते। श्री भगवान उवाच इदं तु ते गुह्यतमं प्रवक्षाम्यन सूयवे ज्ञानं विज्ञान सहितं यज्ञात्वा मोक्षसे सुभात। राज विद्या राज गुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुकं कर्तुमव्ययम्। अश्रद्दधाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसार वर्त्मने। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाहं तेष्वस्थितः न च मस्तानि भूतानि पश्चमे योगमेश्वरं भूतभिन्न च भूतस्थो ममात्मा भूत भावनः। यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मस्तानित्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्ताने कल्पादो विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात्। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासेनवदासेनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्वित्परिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावम् अजानन्तो मम भूतमहेश्वरम्। मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसेमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः भजन्त्यन्यमनसो ज्ञात्वा भूतातिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं क्रतुरहं यज्ञः स्वदाहं महमौषधम् मन्त्रोऽहं महमेवाज्यम् अहमग्निरहं हुतम्। पितामहस्य जगतो माता धाता पितामह वेद्यं पवित्रमुङ्कार ऋक्साम यजुरेव च गतिर्भर्ता प्रभु साक्षी निवास शरणं सुहित प्रभव प्रलयस्थानं निधानं वेजमव्ययम्। तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्योश्च सदसच्चाहमर्जुन। त्रैविद्या मां सोम पापो तपाप यज्ञे रिष्ट्वा स्वर्गं ते प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोक मस्नन्ति दिव्यान् दिव्य देव भोगान्। ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ते। एवं त्रहि धर्ममनुप्रपन्ना गतागतं काम कामा लभन्ते। अनन्याश्चिन्तयन्तो मां ये जना पर्यपासते तेषां नित्याभियुक्तानां योगक्षेमं महाम्यहम्। येऽप्यन्यदेवता भक्त्या यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम्। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामपि जानन्ते तत्त्वे नातश्च वन्ति ते। यान्ति देवव्रता देवान् पितृन्यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम्। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छते तदहं भक्त्युपहृतम् अस्नामि प्रयतात्मनः। यत्करोऽसि यदस्नासि यज्जुहोऽसि ददासि यत् यत्तत्पश्यति कौन्तेय
तत्कुरुस्व मदर्पणम् शुभाशुभ फलैरैवम् मोक्षसे कर्म बन्धनैः सन्न्यास योग युक्तात्मा विमुक्तो मामुपैष्यसि समोहम् सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु माम् भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रम् भवति धर्मात्मा सस्वच्छान्तिम् निगच्छते कौन्तेय प्रतिजानेहि न मे भक्तः प्रणश्यते माम् हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रा तेऽपि यान्ति पराम् गतिम् किम् पुनर्ब्रह्मणा पुण्या भक्त्या राजर्षयस्तथा अनित्यम् सुखम् लोकम् इमम् प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजे माम् नमस्कुरु मामे वैश्यसि युक्त्वैव आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमो अध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ।